हरि ओम शांति शांति शांति। एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। तस्मै पाणिनये नमः। वर्णानाम् उच्चारणकाले हस्तचालनम् इत्यादिकं सर्वम् अधीतम्। अधुना तदनन्तरं स्वरविषये एव किञ्चित् पूर्वं यथा एकः श्लोकः अस्माभिः दृष्टः एव आसीत् तद्वदेव अयं श्लोकः पुनः विद्यते। श्लोकः एवं वर्तते। चाच चाषस्तु वदते मात्रां द्विमात्रं चैव वायसः शिखीरौति द्विमात्रं तु नकुलस्त्वर्धमात्रकम् इति। चाषः इति किंगफिशर इति कश्चन पक्षिविशेषः सः एकमात्रां वदति इति वदन्ति। द्विमात्रं वायसं वदति। वायसः नाम काकः। काकः द्विमात्रिकः यः स्वरः तं द्विमात्रिकं स्वरं वायसः वदति अथवा रौति। शिखीरौति त्रिमात्रं तु। त्रिमात्रं स्वरं शिखि। शिखि नाम मयूरः रौति। रौति नाम सः ध्वनिं करोति इति अर्थः। अर्धमात्रं कः वक्ति इति चेत् नकुलः यः भवति सः नकुलः अर्धमात्रकं स्वरं वक्ति इति। अत्र मात्राकालज्ञानाय अयं श्लोकः प्रस्तुतः। कः पक्षिविशेषः किं मात्राविशेषं वक्ति इति चेत् ह्रस्वः दीर्घः प्लुतः तथा अर्धमात्रकं स्वरम् इति स्वराणां प्रकारत्रयम्। एकमात्रा भवेद् ह्रस्वो द्विमात्रो दीर्घ उच्यते त्रिमात्रस्तु प्लुतो ज्ञेयः व्यञ्जनश्चार्धमात्रकम् इति कश्चन कारिका वर्तते। अस्यां कारिकायाम् एकमात्रिकः स्वरः ह्रस्वः द्विमात्रिकः स्वरः दीर्घः त्रि अथवा त्रिमात्रापेक्षा अधिकः कालः अपेक्षते चेत् प्लुतः पुनश्च अर्धमात्रकं व्यञ्जनं व्यञ्जनं तु अर्धमात्रकम् इति व्यञ्जनानां तथा स्वराणां तत्र विवरणं प्रदत्तम्। कः पक्षिविशेषः किं मात्राविशेषं वक्ति चेत् चाषः। चाषः इत्यस्य अर्थः एवं प्रतिपादितः। चाषः नाम नीलकण्ठः यस्य कण्ठः नीलः वर्तते। मयूरः इति नास्ति किंगफिशर इत्यस्यापि कण्ठः नीलः वर्तते इति कृत्वा सः नीलकण्ठः मात्रां वदति। मात्रां नाम एकमात्रिकं स्वरं सः वदति। एकमेव मात्र ह्रस्वस्वरं सः वदति इत्यर्थः। वायसः नाम काकः द्विमात्रं। द्विमात्रं नाम दीर्घं स्वरं सः वदति इति तात्पर्यम्। ततः शिखी नाम मयूरः। शिखी नाम मयूरः सः शिखी त्रिमात्रं स्वरं नाम प्लुतं स्वरं सः रौति अथवा वदति इति तात्पर्यम्। नकुलः तु पुनः अर्धमात्रकं नाम किं व्यञ्जनकालम् उच्चारयति। व्यञ्जनस्य कालः किम् इति चेत् व्यञ्जनस्त्वर्धमात्रकं। व्यञ्जनः तु अर्धमात्रकं। तदेव अर्धमात्रकं कालम् अथवा मात्रकं नकुलः वक्ति इति तात्पर्यम्। तदेव मात्राज्ञानपूर्वकम् एव उच्चारणीयम् इति भावः। ते यथा ह्रस्वं दीर्घं प्लुतं तथा अर्धमात्रिकं स्वरं ते वदन्ति तद्वत् अस्माभिः एव स्थाने स्थाने यथा स्थानं ह्रस्वदीर्घप्लुत एतेषां सर्वेषां स्वराणां प्रयोगं भवेत् इति तात्पर्यम्। अधुना किंचित ग्रंथ नाम सम्यक उच्चारण महिमा
सम्यक् गुरोः अध्ययनात् महिमा तत्र प्रतिपाद्यते। कूतीर्थादागतं दग्धम् अपवर्णं च भक्षितम् न तस्य पाठे मोक्षोऽस्ति पापाहेरिव किल्बिषात्। कूतीर्थादागतं दग्धम् अपवर्णं च भक्षितम् न तस्य पाठे मोक्षोऽस्ति पापाहेरिव किल्बिषात्। अधुना यदि सम्यक् पाठनम् अथवा पठनं न क्रियते चेत् तत्र दोषाय किल्बिषाय इति उच्यते। साधुपाठेन पापान्मुक्तिः, यदि मन्त्राणां पाठनम् अथवा पठनं सम्यक् भवति चेत् तत्र पापात् मुक्तिः भवति इति फलम्। चित्तशुद्धिर्वा भवति। साधु मंत्र पठनेन either a person or seeker or sadhaka is going to get rid of papam and he is going to get chitta shuddhi, antःकरण शुद्धि। न असाधु पाठेन इति आह कुतीर्थ, यदि सः साधु पाठनं न करोति अथवा मंत्राणाम् उच्चारणं सम्यक् न करोति चेत् किं भवति तद्विषयकम् अयं श्लोकः वर्तते। यत् कुतीर्थात् आगतं यद्दग्धं यत् अपवर्णं यच्च भक्षितं तस्य पाठे, तद्वत् यदि पाठः मंत्राणां पाठः क्रियते चेत् किल्बिषात् मोक्षः नास्ति इति तात्पर्यम्। यदि कुतीर्थात् आगतं, कुतीर्थ नाम किम् अधुना एतत् सर्वम् अधुना एकम् एकं तत्र चतुर्धा ब्रह्मपठन नाम वेदपठन दोषाः वर्तन्ते। प्रथमः दोषः कुतीर्थात् आगतं। कुतीर्थ नाम किम्? अत्र कुतीर्थ इत्यस्य अर्थः भवति आचारहीनः यदि उपाध्यायः वर्तते, यदि सः सम्यक् आचरणं न करोति, तस्य आचरणं यदि सम्यक् नास्ति, कस्य? यः वेदमन्त्रस्य पाठयिता अस्ति, सः यदि सम्यक् न आचरति ततः वेदान् पाठयति चेत् तस्मात् यदि कश्चन वेदम् अधीते, मन्त्रम् अधीते, मन्त्रं गृह्णाति चेत् सः किल्बिषम् एव आवाप्नोति इति तात्पर्यम्। नाम यदि वेदमन्त्राणां पठनं कर्तव्यं चेत् तस्य पाठकः उपाध्यायः अपि तादृक् सम्यक् सदाचार संपन्नः भवेत् इति एकं तात्पर्यम्। द्वितीयं तत्र दोषः उच्यते दग्धम्। दग्धं नाम किम्? निरसम्। निरवधानेन अन्यमनस्केन यदि मन्त्राणाम् उच्चारणं भवति चेदपि पापाय किल्बिषाय एव। नाम मन्त्रस्य उच्चारणवेलायां भवन्तः गायत्री मन्त्रं पठन्ति, गायत्री मंत्र पठन वेलायां यदि चिंतनं किमपि अन्यदेव प्रचलति चेदपि दोषः। यथा भवन्ति खलु, यथा वदन्ति यदि भवन्तः काशीं गच्छन्ति, काशीं गत्वा तत्र शिवस्य प्रार्थना करणीया, किन्तु भवन्तः यदि विष्णुं स्मरन्ति तदपि दोषाय भवति। यस्मिन् स्थाने भवन्तः गच्छन्ति तस्य एव देवतायाः स्मरणं भवेत्। तद्वत् यदि मंत्र उच्चारण वेलायां यदि मंत्र यादृक् भवति तादृक् यदि चिन्तनं नास्ति तदपि किल्बिषाय पापाय भवति इति कृत्वा द्वितीयं दोषः दग्धम्। दग्धं नाम अत्र दग्धम् इत्यस्य नीरसं, यदि तत्र रसता एव नास्ति, एवमेव आर्य करणीयं मया अद्य पारायणं करणीयम् इति कृत्वा करोमि इति भावः वर्तते चेत् अपि किल्बिषाय पापाय। तृतीयः दोषः कः? अपवर्णम्। अपवर्णं नाम यथावत् वर्णस्वरूपरहितत्वेन यदि मन्त्राणाम् उच्चारणं क्रियते, संदिग्धं यदि मन्त्राणाम् उच्चारणं भवति तदपि पापाय एव। असंदिग्धान् स्वरान् ब्रूयात् इति तत्र ऋग्वेद प्रातिशाख्य मध्ये नियमः अस्ति। यस्य मन्त्रस्य उच्चारणं भवति तत्र सन्देहः एव न भवेत्, निस्सन्देहं मन्त्रोच्चारणं भवेत्।
यदि संदेह सहितं संदिग्धं यदि तत्र मंत्र उच्चारणं भवति चेत् अपि किल्बिषाय इति तृतीयः दोषः। चतुर्थः दोषः कः? भक्षितम्। भक्षितं नाम किं? मध्ये मध्ये ग्रस्तं। ग्रस्तं नाम यदि तत्र वर्णत्रयमस्ति, द्वयाणामेव द्वयोः एव वर्णयोः तत्र उच्चारणम्, एकस्य त्यागः इति उदाहरणम् अत्र प्रतिपाद्यते। यथा इ उ सन्धौ सन्धिवचनं, यथा स इन्द्रः इति शब्दः वर्तते, सः इन्द्रः, तत्र विसर्गस्य लोपः भवति, अवशिष्यते स इन्द्रः इति। किन्तु तत्रापि यदि संधि अक्षरं क्रियते अज्ञात्वा, यदि उच्यते सैन्द्रः चदपि दोषाय। इति कृत्वा मंत्र उच्चारण काले एतेषां सर्वेषां विचारः भवेत्। आचार्यः उपाध्यायः सः कीदृशः वर्तते, आचार संपन्नः अस्ति वा न वास्ति वा इति चिन्तनं भवेत्। द्वितीयं तत्र ध्यानेन भाव्यं सर्वदा, in the sense you have to be very careful while pronouncing that particular mantra. सूर्य का कुंती का प्रसंग you know, just for curiosity you cannot, whatever fruit they are going to give, the mantras will be able to give that. So there should not be any sandigdhata, there should not be varna bhakshanam. So these are four dosha. If somebody does that, then tasya नाम ब्रह्मणः, ब्रह्म अत्र ब्रह्म शब्दस्य अर्थः भवति वेद। वेदस्य पाठे, शब्दस्य पाठे, वेद शब्दस्य अथवा वेद मंत्रस्य पाठे पठितुः किल्बिषात् मोक्षः नास्ति, पापात् मुक्तिः नास्ति। उदाहरणं किम् अस्य कृते? उच्यते पापाहेरिव। नाम किम्? अत्र अहिः गृहे वर्तते, किन्तु कीदृशः अहिः? अहिः नाम सर्पः। कस्यचित् गृहे सर्पः विद्यते, दुष्टः, पुनः सः सर्पः कीदृशः? दुष्टः सर्पः, एकदम भयंकर सर्प है, घर में रह रहा है, तो वो व्यक्ति कितना सेफ है? ही इज नॉट। In the similar way, if somebody is doing the Veda Parayanam with dosha, then he is not safe. He is going to, get the papam. So Udharanam is explained, यथा पापः दुष्टः सर्पः यदि कंठं बध्नाति तदा मोक्षः न संभवति इति भवेत्। संभवति। तथैव सदोष ब्रह्मपाठिनः, वेदपाठिनः किल्बिषात् नाम अपराधात्, प्रत्यवायरूपकलुषात्, भ्रष्ट उच्चारणजन्य मलात् मुक्तिर्न संभवति। सो भ्रष्ट उच्चारणम् एव मलः, तस्मात् मलात् अथवा तस्मात् कलुषात्, तस्मात् पापात् मुक्तिः न संभवति। So basically, if somebody is doing wrong pronunciation, he is not going to get the punya, but he will get a pratyavaya. That is the idea. Okay, चतुर्धा ब्रह्म पठनम सदोषम भवति। प्रथमं कुतीर्थात् नाम आचार्यहीन उपाध्यायात् आगतम अथवा गृहीतम। द्वितीयः दोषः दग्धम। दग्धम नाम किं? निरसम, निरवधानेन अथवा अन्यमनस्केन उच्चारितम दोषः। अपवर्णं नाम यथावत् वर्णस्वरूपरहितत्वेन संदिग्धम् उच्चारितं, पुनः दोषाय। चतुर्थं भक्षितं, मध्ये मध्ये ग्रस्तं, यथा अयु संधौ संधिवचनं। यथा उदाहरणं दीयते, सः इन्द्रः इत्यत्र सैन्द्रः इति उच्चारणं दोषाय। अथवा उदाहरणं दीयते, पापाहे गृहे निवसतः यथा मुक्तिः न भवति। यदा कस्यचित् गृहे अहिः वर्तते, पापाहे वर्तते, तस्य गृहे तस्य पुरुषस्य तस्मात् अहेः यथा मुक्तिः न भवति। यदा कथञ्चित् सः सर्पः यथा अवसरं प्राप्नोति तदा दंशं करोति एव। तद्वत् अयं मन्त्रः अपि
पाप निष्पादयिष्यति एव इति तात्पर्यम्। यदा कदा दृष्टिपथम् अवतरन् असौ भयं तनोति पुनश्च गूढ़म् आस्ते तथा आत्मनि कृतवसतेः किल्बिषात् अस्य वेद पाठकस्य मुक्तिः नास्ति इति योज्यम् इति तात्पर्य। जैसे सर्प से उसकी मुक्ति नहीं होती, कैसे भी करके सर्प उसको दष्ट करता ही है, वैसे ही जो वेद पाठक है यदि वो अनवधान से गलत उच्चारण करता है तो उस गलत उच्चारण रूपी मंत्र will affect that person. That is right. Okay. In the viparit way, if somebody does a good parayanam, then what will happen? Sutirthadaagatam vyaktam स्वाम्नाय्यं सुव्यवस्थितं सुस्वरेण सुवक्त्रेण प्रयुक्तं ब्रह्मराजते। सुतीर्थादागतं व्यक्तं स्वाम्नाय्यं सुव्यवस्थितं सुस्वरेण सुवक्त्रेण प्रयुक्तं ब्रह्मराजते। सुतीर्था नाम सत् उपाध्यायात् आगतम अध्ययनेन अधिगतम। नाम यदि कश्चन सदाचार संपन्न आचार्यात् वेदम् अधीते चेत् सः व्यक्तिः ब्रह्मराजते ब्रह्मलोके महीयते इति। द्वितीयं व्यक्तं व्यक्तं नाम किं? स्पष्टं स्पष्टं नाम किं? म्लेच्छन रहितं मलरहितं नाम अस्पष्ट प्रयोग रहितं व्यक्तं सुस्पष्टम् इति तात्पर्यम्। स्वाम्नाय्यं नाम किं? स्वाम्नायं नाम संप्रदायानुगतं, यह संप्रदायात् अधीते। शास्त्र सम्मतं यथा भवति तथा यदि अधीते चेत् सः ब्रह्मलोके महीयते इति तात्पर्यम्। सुव्यवस्थितं प्रत्यक्षरं सुनिश्चितं प्रयोग संपन्नम एवं भूतं यदि कश्चन वेद मंत्रम अधीते सः ब्रह्म नाम वेदः मंत्रः शब्दः वा सुस्वरेण वैश्वर्य रहित लयादीना सुवक्त्रेण। अत्र सुस्वरेण इत्यस्य कः अर्थः? यथा रस्व दीर्घ प्लुत इत्यादि स्वराणां सम्यक् अभ्यासं कृत्वा यः वदति, वैश्वर्य रहितं यदि वदति, पुनः सुवक्त्रेण नाम किम्? अविकृत मुखेन प्रयुक्तं। पुनः वेद मंत्र उच्चारण वेलायां मुखम अपि विकृतं न भवेत् इत्यपि एकम्। यदि कश्चन तद्वत् पठति सः सद् राजते शोभते इति तात्पर्यम्। इह लोके सभासु अमुत्र च दिविषत्सु दीप्यते। नाम सः अस्मिन् लोके तस्य महिमा भवत्येव। सभासु यत्र कुत्रापि स गच्छति सम्यक् मंत्र उच्चारणं करोति चेत् जनाः वदन्ति भोः पश्यन्तु कियत् साधु वेदमन्त्रान् सः उच्चारयति इति कृत्वा अस्मिन् लोके अपि तस्य महिमा वर्तते एव। किन्तु यदा सः दिवङ्गतः भवति, स्वर्गं गच्छति, तत्रापि तस्य महिमा भवत्येव इति तात्पर्यम्। न तादृशः पाठः क्वापि तिरस्कारं लभते उपेक्षां वा लभते इति तात्पर्यम्। यदि सम्यक् वेदमन्त्राणां पाठनं यः करोति पठनं यः करोति सः सर्व स्वर्गलोके अपि महीयते इह लोके अपि महीयते इति तात्पर्यम्। सः शोभते, सः राजते। तस्य कृते ऋग्वेदे अयं मन्त्रः उच्यते। उत त्वः पश्यन्न ददर्श वाचमुत त्वं शृण्वन्न शृणोत्येनाम् उत त्वस्मै त्वन्वं विसत्रे जायेव पत्ते उशति सुवासा। अयं वेदमन्त्रः उच्यते। पुनश्च भारवी अपि अत्र तस्य मतं प्रतिपादयति। अस्य अर्थः अत्र प्रदत्तः वर्तते सम्यक्। एतत् पठामः। कोई इस वाणी को देखते हुए भी, यही है ना, देखते हुए भी नहीं देखता और कोई इसे सुनते हुए भी नहीं सुनता,
जबकि किसी के लिए यह वाणी स्वयं को उसी प्रकार प्रकाशित कर देती है जिस प्रकार सुवासिनी पत्नी स्वयं को पति के सम्मुख उपस्थित कर देती है. So basically, one who does a Brahma Upasana, in the sense Akshara Upasana, that Akshara Upasana will reveal himself towards that person, like a Suvasini Patni, in the sense a Pativrata Patni, she will be surrender herself towards that person, Pati. In the similar way, if somebody is doing good chanting, all the mantras will reveal their power to that person. That is the idea. And Bharvi also explains that विविक्त वर्णाभरणा शुकश्रुति प्रसादयन्ति हृदयान्यपि द्विषाम प्रवर्तते नाकृत पुण्य कर्मणाम प्रसन्न गंभीर पदा सरस्वती. मीन्स व्हाट? पृथक पृथक चमकते हुए वर्ण रूपी अलंकारों से रंजित अथवा सज्जित कर्ण प्रिय शत्रुओं के भी हृदय को निर्मल करती हुई प्रसन्न और गंभीर पदों वाली सरस्वती उन पर कृपा नहीं करती जिन्होंने पुण्य कर्म न किए हो. सो बेसिकली द सरस्वती विल डू will be pleased with a person who does sadhu ucharanam, who does the akshara seva. That is the idea. Okay. Avinash ji, Hmm. sorry. I was just getting lost where you were reading. If you can use the pointer to point where you are, that will be good. Acha, acha. In that book you were saying, right? Yeah, I was getting lost where you were, which part you were reading. Okay. Here, actually, the mantra was उतत्वम. कहा गया वो? यहाँ ऋग्वेद मंत्र. करेक्ट. दिस वॉज द मंत्र. उतत्व इति. अत्र तस्य अर्थः प्रतिपादितः. कोई इस वाणी को देखते हुए ये उसका अर्थ था. और उसके बाद भारवी का ये मंत्र है, मंत्र नहीं, श्लोक है. विविक्त वर्णाभरणा सुखश्रुति वगैरह वगैरह. उसका एक्सप्लेनेशन उन्होंने यहाँ दिया. जो व्यक्ति ऐसे सरस्वती की उपासना करता है तो उसके ऊपर सरस्वती प्रसन्न होती है. जो पुण्य कर्म करता है उसके ऊपर सरस्वती प्रसन्न होती है. बेसिकली दिस वाज द आइडिया. कृतपुण्यता तावत् सैव सह सौष्ठवेन वर्ण उच्चारणं संपद्येत इति तात्पर्यम. नाम किम? यदि पुण्य कर सरस्वती की यदि आशीर्वाद अपेक्षित है तो उसके लिए पुण्य कर्म करनी है. और पुण्य कर्म कौन से पुण्य कर्म? सुष्ठु उच्चारणम एवं पुण्य कर्म. यदि कुछ भी आप उच्चारण कर रहे हो, चाहे वो गीता हो, चाहे कोई भी ग्रंथ हो, चाहे कोई भी श्लोक हो, उनका अच्छे से उच्चारण करना ही एक उत्तम कार्य है. उससे पुण्य प्राप्ति होगी और सरस्वती मैया उसके ऊपर प्रसन्न होगी. दैट इज एक्सप्लेन. If again there is a story, big story about if somebody does not free attention, does not do a samyak ucharanam, then there would be some loss of that person. There is a shloka now. There are typos. Again, I will make sure that there should not be वाग्वज्रो. So वाग्वज्रो इति भवेत्. मंत्रो हीनस्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुस्वरतोपराधात्. मंत्रो हीनस्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुस्वरतोपराधात्. मंत्रः स्वरतः वा वर्णतः वा हीनः यदि अस्ति अथवा सः मिथ्या प्रयुक्तः यदि अस्ति चेत् न तमर्थमाह.
चेत् तस्य प्रयोजनं न सिद्ध्यति। प्रयोजनं तु न सिद्ध्यति किन्तु विपरीतं फलमपि लभ्यते। सः पाठकः, सः वाग्वज्रो यजमानं हिनस्ति। उदाहरणं किं? यथा इन्द्रशत्रुः स्वरतोपराधात्, you know that there is a big story. There was a rishi called Twashta and he had a son. He performs tapashcharya and tries to defeat Indra, etc. That was the story. And Indra was so powerful, he just killed his son, Twashta's son. Then Twashta gets very much angry and he starts performing yajna, and where he calls Brahmanas and says, "O Brahmanas, please chant this mantra." What is that mantra? Indra Shatrur Vivardhasva. Means I should get a son who will be able to kill the Indra. This is how he does the prarthana, and he asks Brahmanas to do the chanting of this mantra. But there is a logic, or there is a science behind mantra chanting. Indra Shatru Vivardhasva. This is the mantra. If somebody chants Indra Shatru Vivardhasva as Adi Udatta, then there would be Bahuvri Samasa. Okay? And if somebody chants Antodatta, then there would be Tatpurusha Samasa. मतलब इंद्र है शत्रु जिसका, ऐसा व्यक्ति वर्धमान हो गए, मतलब स्वयं इंद्र ही वर्धमान हो गए, वो हो गया बहुव्रीहि। और इंद्र से शत्रु हो जो है, उसका नाम था वृत्त, वृत्र, ऐसा उसका वृत्रासुर उसका नाम था, तो वो बढ़ जावे। एक्चुअली ही वांटेड टू strengthen Vritrasura by chanting or by performing this yajna. But the Brahmanas, they chanted Adi Udatta mantra, and even Indra itself got powerful, and again he killed Vritrasura, another son. So this is the story. The story is given in this mantra. तो वर्ण उच्चारणे शब्द उच्चारणे वा दोषः आयाति चेत् का हानिः? यदि एवं शंकाः मनसि अस्ति चेत् दृष्टान्तेन उच्यते मंत्रो हीनः इति। स्वरतः हीनः नाम अधुना स्वरतः हीनः किदृक्? त्रैस्वर्यं तत्र भवति, स्वर संपत्तिः भवति। किं? ह्रस्वः, दीर्घः, प्लुतः, उदात्त, अनुदात्त, स्वरितः इति स्वरप्रकाराः वर्तन्ते खलु। तत्स्वररहितं यदि कश्चन मंत्रम् उच्चारयति, अथवा वर्णतः हीनः साधु उच्चारण विकल वर्णः यदि कश्चन उच्चारयति चेत् दोषाय। समुच्चारणे लेट मी यूज द पॉइंटर। समुच्चारणे कृत अनवधानः मन्त्रः किल मिथ्या प्रयुक्तः भवति। मिथ्या प्रयुक्तः नाम किम् इति चेत् यदि अनवधानः तत्र भवति, नाम अवधानता यदि मंत्र उच्चारण नास्ति चेत् तस्य अर्थः मिथ्या प्रयुक्तः। मंत्रः कीदृशः भवेत्? स्वरहीनः न भवेत्। स्वरहीनः न भवेत्, पुनः वर्णहीनः न भवेत्, पुनः मिथ्या प्रयुक्तः न भवेत्। मिथ्या प्रयुक्तः नाम यदा मंत्र उच्चारणं भवेत् सावधानेन भाव्यम् इति तात्पर्यम्। यदि सावधानता नास्ति चेत् सः मंत्र मिथ्या प्रयुक्तः इति ज्ञायते। फलशून्यत्वात् अन्यथा फलप्रसक्तित्वात् मंत्रस्य प्रयोगः मिथ्यात्वं वहति। यदि कश्चन एतादृक् दोषम् आचरति चेत् सः उत्तमं फलं तु न लभते, किन्तु अन्यथा फलं प्राप्नोति। कुतः? उच्यते तम् अर्थं न आह, यत् फलं फलप्राप्तिः तत्र भवेत् तत् फलप्राप्तिः न भवति इति तात्पर्यम्। यस्मै प्रयोजनाय मन्त्रः प्रयुज्यते तत् प्रसूतगेयो अर्थः अभिप्रेतः तम् अर्थं नाह न ब्रूते न प्रकाशयति इति तात्पर्यम्। ननु अस्तु प्रयोगः निरर्थकः एव स्यात्, फलप्रसवः मा भूत्, I don't want any fruit from that mantra, then what is the hani? I don't want any fruit, but I will chant that mantra, then I will chant a galat mantra,
अस्पष्ट और दुष्ट मंत्र, देन व्हाट विल हैपन? का हानिः इति चेत् आह विपरीत फलस्य संभवात्। यू विल नॉट गोइंग टू गेट गुड फ्रूट, बट देयर वुड बी विपरीत फलम्। अतः सः मंत्रः यः अतः न मंत्रः भवति प्रत्युत वाग्वज्रः भवति। दैट इज नॉट दुष्ट मंत्र, इज नॉट मंत्र, इट इज साक्षात वज्र। That Vajra will kill the chanter. That is the idea. Vageva Vajraha. So whatever mantra he is chanting, that is only Vajra. And Vag Vajra, Saha Vag Vajra, Kimva Vag Vajraha, Iva Vag Vajraha. Why it is called Vag Vajraha? Because Tadrushaha Vag Vajraha Yajamanam Hinasti. One who is performing the yajna, that mantra is going to kill that person. Not kill, but he will going to use some hani to that mantra. उदाहरणं किम् अस्य कृते? यथेन्द्र शत्रु शब्दः स्वरतः स्वरमात्र कृतात् अपराधात् वृत्रमेव जघान न इंद्र. So basically he chanted the mantra to kill Indra, but he didn't chant it properly, so he got viparita phalam. जिसके लिए चैंट किया जिसके लिए वो चैंट कर रहे थे वो मंत्र, उसका फल क्या प्राप्त होना था कि वृत्र जो था वो पावरफुल बन जाए और वो वृत्र इंद्र का वध कर दे. दैट वाज द पर्पस. बट अपराधात वृत्रमेव जगान, दैट मंत्र इटसेल्फ किल्ड दैट वृत्रम एंड इंद्र बिकम पावरफुल, न इंद्रम, isn't it? वृत्रमेव जगान इंद्रम न जगान. जगान मतलब मार दिया, वृत्र को ही मार दिया उस मंत्र ने, इंद्र को नहीं मारा. अत्र इदं विपाख्यानम् इंद्रेण त्वष्टुः पुत्रोः विश्वरूप जग्नि. So there was a Twashta, he was an asura and his son was Vishwarupa, and actually Indra killed that Vishwarupa. क्रुद्धः त्वष्टा पुरंदरवधाय यागम अभिचारिकम वितेने. Then that Twashta got angry and he started performing yajna. Okay, तत्र ऋग्विद्भिः इंद्रशत्रुर्विवर्धस्व इति मंत्रेण आहुतिर्दत्ता. So now Brahmanas were asked to give the ahuti by chanting this mantra इंद्रशत्रुर्विवर्धस्व. But mantre तैः ब्राह्मणैः आदि उदात्तता कृता. तेन बहुव्रीहि समासे बहुव्रीहौ प्रकृत्या पूर्वपदम इति पूर्वपद प्रकृति स्वरेण इंद्र शब्दः आदि उदात्तः अस्ति. So basically in this mantra I swar was udatta and they chanted udatta swara. तथा च इंद्रः शत्रुः शातयिता मारकः यस्य सः इति अर्थः भवति. इंद्र एव मारयिता यस्य सः, नाम इंद्र ही उसका मारयिता हो गया, ऐसा तात्पर्य. अतः यागात् अग्नेः उत्पन्नस्य वृत्रस्य घातकः इंद्रः बभूवः. उस यज्ञ से वृत्र की उत्पत्ति तो हो गई, लेकिन इंद्र ने उसको मार दिया क्योंकि ये पावरफुल हो गया था. और अग्रे उच्यते तथा च इंद्रः ये अभूत तथा च घातक. यदि इंद्रस्य शत्रु शातयिता यष्टि इति षष्ठी तत्पुरुषेण प्रयोगः कृतः अभविष्यत् तर्हि वृत्रः इंद्रस्य शातयिता अभविष्यत्. यदि उन्होंने अंतोदात्त उच्चारण करते तो उस समय कदाचित वृत्र पावरफुल होता और वो इंद्र को मार देता, लेकिन वैसा नहीं हुआ. तत्पुरुषे ही समासस्य इति सूत्रेण अंतोदात्तता भवेत्. सह न ऋत्वेद्भिः कृता इति कृत्वा